श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी। श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणम् कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी। तपनेन्त्वग्दिनयनः तापानपचिनोतु नः तापनीयरहस्यानां सारः कामासिका हरिः। आकण्ठवादिपुरुषं कण्ठीरवमुपरि कुण्ठितारातिं वेगोपकण्ठसङ्घात् विमुक्तवैकुण्ठबहुमतिमुपासे। बन्धुमखिलस्य जन्तोः बन्धुरपर्यङ्कबन्धरमणीयं विषमविलोचनमीडे वेगवती पुलिनकेरि नरसिंहम्। स्वस्थानेषु मरुद्गणान् नियमयन् स्वाधीन सर्वेन्द्रियः पर्यङ्कस्थिरधारणा प्रकटितप्रत्यङ्मुखावस्थितिः प्रायेण प्रणिपेदुषां प्रभुरसौ योगं निदं शिक्षयन् कामानाथदुतादशेषजगतां कामासिका केसरी। विखस्वरनखस्वरुक्षतहिरण्यवक्षस्थली निरर्गलविनिर्गरधृतिरसन्धुसन्ध्यायिताः अवन्तु मदनासिकामनुजपञ्चवक्त्रस्य माम् अहं प्रथमिकामितः प्रकटिता हवाबाहवः। सटापटलभीषणे सरभसाट्टहासोद्भटे स्फुरत्कृतिपरिस्फुरद्भ्रुकुटिकेऽपि वक्त्रे कृते कृपाकपटकेसिरिन्दनुदडिम्बदत्तस्तना सरोजसदृशा दृशा व्यतिभिषज्यते व्यज्यते त्वयि रक्षति रक्षकैः किमन्यैः त्वयि चारक्षति रक्षकैः किमन्यैः इति निश्चदधीश्रयामि नित्यम्। गृहरे वेगवती तटाश्रयन् त्वाम् त्वयि रक्षति रक्षकैः किमन्यैः त्वयि चारक्षति रक्षकैः किमन्यैः इति निश्चदधीश्रयामि नित्यम्। नृहरे वेगवती तटाश्रयन् त्वाम् इत्थं स्तुतस्य कृतिहाष्टभिरेष पद्यैः श्रीवेङ्कटेशरचितैस्त्रिदशेन्द्रवन्द्यः दुर्दान्तघोरदुरितद्विरतेन्द्रभेदी कामासिकानरहरिर्वितनोतु कामान्। इत्थं स्तुतस्य कृतिहाष्टभिरेष पद्यैः श्रीवेङ्कटेशरचितैस्त्रिदशेन्द्रवन्द्यः दुर्दान्तघोरदुरितद्विरतेन्द्रभेदी कामासिकानरहरिर्वितनोतु कामान्। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।